The big secret of how to find happy, meaningful success. सुखदायी अर्थपूर्ण सफलता प्राप्तुं वा महत्वपूर्ण रहस्यम. Written by David Green and read by me, स्वामी आत्मविद्यानंद. डेविड ग्रीन द्वारा लिखितं च स्वयं आत्मविद्यानंदेन पठितं. Pour yourself a cuppa. स्वयमेव एकं चषकं पातयतु. Kick off your shoes. पादत्राणानि पादं पातयतु. Put up your feet. पादौ उपरि धारयतु. Relax. विश्रान्ति. Take a minute or two just for you. एकं द्वौ क्षणं ग्रहीतु. केवलं तव हेतोः. Gently breathe in and out of the nose. मृदुं प्राणस्य नासिकायाम् आविश्य च निर्गम्य च. Anchor yourself in the flow of the moment. प्रत्येक श्वासस्य जीवनबलम् अनुभवन्तु. The key to instant calmness. तत्काल शान्त्याः कुञ्जिका. Love and prayers to you all. भवद्भ्यः सर्वेभ्यः प्रेम्णः प्रार्थनाभ्यश्च. Good luck with the book, David. पुस्तकस्य कृते शुभं भवतु.